ஸ்ரீ ஜெகதம்பாயே நமஹ. ஏகத்ரிம்சோத்தியாயः. இதிலிருந்து 10 சாப்டர் தேவி கீதை அப்படின்னு சொல்கிறான். ஜனமேஜய உவாச தராதர அதீஷமௌலவ் ஆவிராசீத் பரம்மஹ யதுக்தம் பவதா பூர்வம் விஸ்தராத் வதஸ்வமே கஹ விரஜ்யேத மதிமான பிபன் சக்தி கதாமிருதம் சுதாம் தோபி பதாமிருத்யுः ச ந ஏத शृण्वतः भवेत्. व्यास उवाच धन्यो असि कृतकृत्यो असि शिक्षितः असि महात्मभिः भाग्यवान् असि यद्देव्यां निर्व्याज्या भक्तिः अस्ति ते. शृणु राजन् पुरावृत्तं सती देहे अग्निभर्जिते भ्रान्तः शिवस्तु बभ्राम क्वचित् देशे स्थिरः अभवत्. प्रपञ्चभानरहितः समाधिगतमानसः ध्यायन् देवी स्वरूपं तु कालं निन्येस आत्मवान्. सौभाग्यरहितं जातं त्रैलोक्यं स चराचरं शक्तिहीनं जगत्सर्वं स अब्धिद्वीपं स पर्वतम्. आनन्दः शुष्कतां यातः सर्वेषां हृदय अन्तरे उदासीनाः सर्वलोकाः चिन्ता जर्जरचेतसः सदा दुःख उददौ मग्नाः रोगग्रस्ताः तदा अभवन्. ग्रहाणां देवतानां च वैपरीत्येन वर्तनम् अधिभूत अधिदैवानां सति अभावात् नृप अभवन्. अथ अस्मिन्नेव काले तु तारक आख्यः महा असुरः ब्रह्मदत्तवरः दैत्यः अभवत्. त्रैलोक्यनायकः शिव औरसस्तो यः पुत्रः स ते हन्ता भविष्यति इति कल्पितमृत्युः स देवदेवैः महा असुरः. शिव औरससुत अभावात् जगर्ज च ननन्द च तेन च उपद्रुताः सर्वे स्वस्थानात् प्रच्युताः सुराः. शिव औरससुत अभावात् चिन्ताम् आपुः दुरत्ययां न अङ्गना शङ्करस्य अस्ति कथं तत्सुत सम्भवः. अस्माकं भाग्यहीनानां कथं कार्यं भविष्यति इति चिन्तातुराः सर्वे जग्मुः वैकुण्ठमण्डले शशंसुः हरिम् एकान्ते स च उपायं जगादः. कुतश्चिन्ता आतुराः सर्वे कामकल्पद्रुमा शिवा जागर्ति भुवनेशाने मणिद्वीप अधिवासिने. अस्माकम् अनया देव तद् उपेक्षा अस्ति न अन्यथा. शिक्षाय एव इयं जगन्मात्रा कृता अस्मत्शिक्षणाय च. लालने ताडने मातुः न अकारुण्यं यथा अर्भके तद्वदेव जगन्मातुः नियन्त्रया गुणदोषयोः अपराधः भवति एव तनयस्य पदे पदे. कः अपरः सहते लोके केवलं मातरं विना. तस्माद् यूयं परां वां तां शरणं यात माचिरं निर्व्याजया चित्तवृत्त्या सा वः कार्यं विधास्यति इति आदिश्य सुरान् सर्वान् महाविष्णुः स्वजायया संयुतः निर्जगाम आशु देवैः सह सुराधिपः. आजगाम महाशैलं हिमवन्तं नगाधिपम् अभवंश्च सुराः सर्वे पुरश्चरण कर्मिणः. अम्बा यज्ञविधान अज्ञाः अम्बा यज्ञं च चक्रिरे. अम्बा यज्ञविधानज्ञाः अम्बा यज्ञं च चक्रिरे. तृतीयादिव्रतानि आशु चक्रुः सर्वे सुरा नृप. केचित् समाधिनिष्णाताः केचित् नामपरायणाः केचित् सूक्तपराः केचित् नामपरायण उत्सुकाः मन्त्रपारायणपराः केचित् कृष्णादिकारिणः अन्तर्यागपराः केचित् न्यासपरायणाः हृल्लेखपराशक्तेः पूजां चक्रुः अतन्त्रिताः. इत्येवं बहुवर्षाणि कालः अगात् जनमेजय. अकस्मात् चैत्रमासीय नवम्यां च भृगोः दिने प्रादुर्बभूव पुरतः तन्महः श्रुतिबोधितं. चतुर्दिक्षु चतुर्वेदैः मूर्तिमद्भिः अभिष्टुतं. कोटिसूर्यप्रतीकाशं चन्द्रकोटिसुशीतलं विद्युत्कोटिसमान आभ अरुणं तत्परं महः. नैव च ऊर्ध्वं च तिर्यक् न मध्ये परिजग्रभत्. आद्यन्तरहितं तत्तु न हस्तादि अङ्गसंयुतं न च स्त्रीरूपमथवा न पुंरूपम् अथ उभयं. दीप्त्या पिधानं नेत्राणां तेषामासीन् महीपते. पुनश्च धैर्यमालभ्य यावत् ते ददृशुः सुराः तावत् तदा एव स्त्रीरूपेण आभा दिव्यं मनोहरं
अतीव रमणीय अङ्गीं कुमारीं नवयौवनाम् उद्यत्पीनकुचद्वन्द्व अनिन्दित अम्बोजकुड्मलां रणत्किङ्किणिका जाल सिञ्चत् मञ्जीरमेखलां कनक अङ्गदकेयूर ग्रैवेयक विभूषिताम् अनर्घ्यमणि सम्भिन्न गलबन्ध विराजितां तनुकेतक सम्राजन् नील भ्रमर कुन्तलां नितम्बबिम्ब सुभगां रोम राजी विराजितां कर्पूर शकल उन्मिश्र ताम्बूल पूरित आननां कनत्कनकताडङ्ग विटङ्ग वदनाम्बुजाम् अष्टमी चन्द्रबिम्ब आभललाटाम् आयत ब्रुवं रक्त अरविन्द नयनाम् उन्नसां मधुर अधरां कुन्दकुड्मल दन्ताग्रां मुक्ताहार विराजितां रत्नसम्भिन्न मुकुटां चन्द्ररेखा अवतंसिनीं मल्लिका मालती माला केशपाशा विराजितां काश्मीरबिन्दुनिटिलां नेत्रत्रयविलासिनीं पाश अङ्कुशवरा अभीति चतुर्बाहुं त्रिलोचनां रक्तवस्त्रपरिधानां धाडिमी कुसुमप्रभां सर्वशृङ्गारवेषाढ्यां सर्वदेव नमस्कृतां सर्व आशापूरिकां सर्वमातरं सर्वमोहिनीं प्रसादसुमुखीम् अम्बां मन्दस्मिता मुकाम्बुजाम् अव्याजकरुणामूर्तिं ददृशुः पुरतः सुराः दृष्ट्वा तां करुणामूर्तिं प्रणेमुः सादरं सुराः वक्तुं न अशक्नुवन् किञ्चित् बाष्पसमृद्धनिस्वनाः कथञ्चित् स्थैर्यम् आलभ्य भक्त्या च आनतकन्दराः प्रेम अश्रुपूर्णनयनाः तुष्टुवुः जगदम्बिकां देवावूचुः नमो देवे महादेवे शिवायै सततं नमः नमः प्रकृते भद्रायै नियताः प्रणताः स्मत्तां तामग्निवर्णां तपसा ज्वलन्तीं वैरोचिनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसे नमः देवीं वाचं अजनयन्त देवाः तां विश्वरूपाः पशवः वदन्ति सानः मन्द्रेषु ऊर्जं दहानां धेनुः वाग् अस्मान् उपसृष्टुता ये तु कालरात्रिं ब्रह्मसुतां वैष्णवीं स्कन्दमातरं सरस्वतीम् अदितिं दक्षदुहितरं नमामः पावनां शिवां महालक्ष्मी च विद्महे सर्वशक्ते च धीमहि तन्नः देवी प्रचोदयात् नमो विराटरूपिण्यै स्वरूपिण्यै नमः सूत्रात्ममूर्तये नमो अव्याकृतरूपिण्यै नमः श्रीब्रह्ममूर्तये यद् अज्ञानात् जगद्भाति रज्जुसर्पस्रगादिवत् यद् ज्ञानात् लयम् आप्नोति नुमः तां भुवनेश्वरीं नुमः तत्पदलक्ष्यार्थां चिदेकरस्वरूपिणीम् अखण्ड आनन्दरूपां तां वेदतात्पर्यभूमिकां पंचकोश अतिरिक्तां ताम् अवस्थात्रय साक्षिणीं नुमः त्वंपदलक्ष्यार्थां प्रत्यगात्मस्वरूपिणी नमः प्राणरूपायै नमो ह्रीङ्कारमूर्तये नानामन्त्रात्मिकायै ते करुणायै नमो नमः इति स्तुता तदा देवैः मणिद्वीपादिवासिनी प्राहवाचा मधुरया मत्तकोकिलनिस्वना देवी उवाच वदन्तु विबुधाः कार्यं यदर्थं इह सङ्गताः वरदा अहं सदा भक्तकामकल्पद्रुमा अस्मि च तिष्ठन्त्या मयि का चिन्ता युष्माकं भक्तिशालिनां समुद्धरामि मद्भक्तान् दुःखसंसारसागरात् इति प्रतिज्ञां मे सत्यां जानीत विबुधोत्तमाः इति प्रेम आकुलं वाणीं श्रुत्वा सन्तुष्टमानसाः निर्भयाः निर्जराः राजन् ऊचुः दुःखं स्वकीयकं देवावूचुः न अज्ञातं किञ्चिदपि अत्र भवत्या अस्ति जगत्त्रये सर्वज्ञया सर्वसाक्षिणी रूपिण्या परमेश्वरी तारकेण असुरेन्द्रेण पीडिताः स्मः दिवानिशं शिव अङ्गजात वदः तस्य निर्मितः ब्रह्मणा शिवे शिव अङ्गना तु न एव अस्ति जानासि त्वं महेश्वरी सर्वज्ञपुरतः किं वा वक्तव्यं पामरैः जनैः एतदुद्देशतः प्रोक्तम् अपरं तर्कय अम्बिके सर्वदा चरण अम्बोजे भक्तिः स्यात् तव निश्चला प्रार्थनीयम् इदं मुख्यम् अपरं देहहेतवे इति तेषां वचः श्रुत्वा प्रोवाच परमेश्वरी मम शक्तिस्तु या गौरी भविष्यति हिमालये
शिवाय सा प्रदेया स्यात् सा वः कार्यं विधास्यति भक्तिः मच्चरण अम्बोजे भूयात् युष्माकम् आदरात् हिमालयः हि मनसा माम् उपास्ते अतिभक्तितः ततः तस्य गृहे जन्म मम प्रियकरं मतं व्यास उवाच हिमालयः अपि तच्छ्रुत्वा अति अनुग्रहकरं वचः बाष्पैः समृद्धकण्ठाक्षः महाराज्ञीं वचः अब्रवीत् महत्तरं तं कुरुषे यस्य अनुग्रहम् इच्छसि नो चेत् क्व अहं जडः स्थाणुः क्व तं त्वं सच्चित् स्वरूपिणी असम्भाव्यं जन्म शतैः त्वत्पितृत्वं मम अनघे अश्वमेधादिपुण्यैः वा तत्समाधिजैः अद्य प्रपञ्चे कीर्तिः स्यात् जगन्माता सुता अभवत् अहो हिमालयस्य अस्य धन्यः असौ भाग्यवान् इति यस्याः तु जठरे सन्ति ब्रह्माण्डानां च कोटयः सा एव यस्या सुता जाता कः वा स्यात् तत्समो भुवि न जाने अस्मत्पितॄणां किं स्थानं स्यात् निर्मितं परम् एतादृशानां वासाय येषां वंशो अस्ति मादृशः इदं यथा च दत्तं मे कृपया प्रेमपूर्णया सर्ववेदान्तसिद्धिं च त्वद्रूपं ब्रूहि मे तथा योगं च भक्तिसहितं ज्ञानं च श्रुतिसम्मतम् वदस्व परम ईशानि त्वमेव अहं यतः भवेः व्यास उवाच इति तस्य वचः श्रुत्वा प्रसन्नमुखपङ्कजा वक्तुम् आरभत अम्बासा रहस्यं श्रुतिगूहितम् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रनामसंहितायां सप्तमस्कन्धे हिमालयगृहे पार्वतीजन्मविषये देवान् प्रति देवी कथनवर्णनं नाम 31 सर्वं जगदम्बार्पणमस्तु। अथ 33 देवी उवाच मन्मायाशक्तिसंक्षिप्तं जगत्सर्वं चराचरं सापि मत्तः पृथङ्माया नास्ति एव परमार्थतः व्यवहारदृशा सा इयं विद्या माया इति विश्रुता तत्त्वदृष्ट्या तु नास्ति एव तत्त्वमेव अस्ति केवलं सा अहं सर्वं जगत् सृष्ट्वा तद अन्तः प्रविशामि अहं माया कर्मादिसहिता गिरे प्राणपुरस्सरा लोकान्तरगतिः नो चेत् कथं स्यात् इति हेतुना यथा यथा भवन्ति एव माया भेदाः तथा उपाधिभेदात् भिन्ना अहं घटाकाश आदयः यथा उच्च नीचादिवस्तूनि भासयन् भास्करः सदा न दुष्यति तथा एव अहं दोषैः लिप्ता कदापि न मया बुद्ध्यादिकर्तृत्वम् अद्यस्य एव अपरे जनाः वदन्ति च आत्मा कर्म इति विमूढाः न सुबुद्धयः अज्ञानभेदतः तद्वत् मायाया भेदतः तथा जीव ईश्वर विभागश्च कल्पितः मायया एव तु घटाकाश महाकाश विभागः कल्पितः यथा तथैव कल्पितः भेदः जीवात्मा परमात्मनोः यथा जीवबहुत्वं च मायया एव न च स्वतः तथा ईश्वर बहुत्वं च मायया न स्वभावतः देह इन्द्रियादिसङ्घात वासना भेदभेदिता अविद्या जीवभेदस्य हेतुः न अन्यः प्रकीर्तितः गुणानां वासना भेद भेदिताया धराधर माया सापरभेदस्य हेतुः न अन्यः कदाचन मयि सर्वमिदं प्रोतं ओतं च धरणीधर ईश्वरो अहं च सूत्रात्मा विराडात्मा अहमस्मि च ब्रह्मा अहं विष्णुरुद्रौ च गौरी ब्राह्मी च वैष्णवी सूर्यो अहं तारकाश्च अहं तारकेशः तथा अस्मि अहं पशुपक्षिस्वरूपा अहं चाण्डालो अहं च तस्करः व्याधो अहं क्रूरकर्मा अहं सत्कर्मा अहं महाजनः स्त्री पुं नपुंसक आकारः अपि अहमेव न संशयः यच्च किञ्चित् त्वक्चिद् वस्तु दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य अहं सर्वदा स्थिता न तदस्ति मया त्यक्तं वस्तु किञ्चित् चराचरं यदि अस्ति चेत् तत् शून्यं स्याद् वन्द्यापुत्रोपमं हि तत् रज्जुः यथा सर्पमाला भेदैः एका विभातिः तथा एव ईशादिरूपेण भामि अहं न अत्र संशयः अधिष्ठान अतिरेकेण कल्पितं तन्न भासते तस्मात् सत्तया एव
एतत् सत्तावान् न अन्यथा भवेत्। हिमालय उवाच यदा वदसि देवेशि समष्टि आत्मवपुः तु इदं तथैव द्रष्टुमिच्छामि यदि देवी कृपामयी। व्यास उवाच इति तस्य वचः श्रुत्वा सर्वे देवाः स विष्णवः ननन्दुः मुदितात्मानः पूजयन्तश्च तद्वचः। अत देवपथं ज्ञात्वा भक्तकामदुगा शिवा अदर्शयन् निजं रूपं भक्तकामप्रपूरणी। अपश्यन्स्ते महादेव्याः विराड् रूपं परात्परं। द्यौः मस्तकं भवेद् यस्य चन्द्रसूर्यौ च चक्षुषी दिशश्रोत्रे वचो वेदाः प्राणो वायुः प्रकीर्तितः। विश्वं हृदयमिति आहुः पृथ्वी जगनं स्मृतं। नवस्थलं नाभिसरः ज्योतिश्चक्रम् उरस्थलं। महर्लोकस्तु ग्रीवा स्यात् जनर्लोकः मुखं स्मृतं। तपर्लोकः रराटिस्तु सत्यलोकात् अधस्थितः। इन्द्रादयः बाहवः स्युः शब्दस्त्रोत्रं महा ईशितुः। नासत्यदस्रौ नासेस्तः गन्धः घ्राणं स्मृतो बुधैः। मुखम् अग्निः समाख्यातः दिवा रात्रि च पक्ष्मणिः। ब्रह्मस्थानं भ्रूविजृम्भः अपि आपः तालुः प्रकीर्तिताः। रसो जिह्वा समाख्याता यमः दंष्ट्रा प्रकीर्तिता। दन्ताः स्नेहकला यस्य हासः माया प्रकीर्तिता। सर्गस्तु अपाङ्गमोक्षः स्याद् व्रीडा ऊर्ध्व ओष्ठः महेशितुः। लोभः स्याद् अधरोष्ठः अस्य अधर्ममार्गस्तु पृष्ठभूः। प्रजापतिश्च मेढ्रं स्यात् यः स्रष्टा जगतीतले। कुक्षिः समुद्रा गिरयः अस्तीनि देव्याः महेशितुः। नद्यः नाड्यः समाख्याता वृक्षा केशाः प्रकीर्तिताः। कौमारयौवनजरावयः अस्य गतिः उत्तमा। बलाहकास्तु केशाः स्युः सन्ध्ये तु वाससि विभो। राजन् श्रीजगदम्बायाः चन्द्रमाः तु मनस्मृतः। विज्ञानशक्तिस्तु हरि रुद्रः अन्तःकरणं स्मृतम्। अश्वादिजातयः सर्वाः श्रोणिदेशे स्थिता विभोः। अतलादिमहालोकाः कटि अधो भागतां गताः। एतादृशं महारूपं ददृशुः सुरपुङ्गवाः। ज्वालामाला सहस्राढ्यं लेलिहानं च जिह्वया। दंष्ट्रा कटकटारावं वमन्तं वह्निम् अक्षिभिः। नाना आयुधधरं वीरं ब्रह्मक्षत्र ओदनं च यत्। सहस्रशीर्षनयनं सहस्रचरणं तथा कोटिसूर्यप्रतीकाशं विद्युत्कोटिसमप्रभं। भयङ्करं महाघोरं हृद् अक्ष्णोः त्रासकारकं। ददृशुस्ते सुरा सर्वे हाहाकारं च चक्रिरे। विकम्पमानहृदया मूर्छाम् आपुः दुरत्ययां। स्मरणं च गतं तेषां जगदम्बा इयम् इति अपि। अथ ते ये स्थिताः वेदाः चतुर्दिक्षु महाविभोः। बोधयामासुः अत्युग्रं मूर्च्छातः मूर्छतान् सुरान्। बोधयामासुः अत्युग्रं मूर्छातः मूर्छितान् असुरान्। अथ ते धैर्यमालम्ब्य लब्ध्वा च श्रुतिम् उत्तमां। प्रेम अश्रुपूर्णनयनाः रुद्धकण्ठाः तु निर्जराः। बाष्पगद्गदया वाचा स्तोतुं उपचक्रिरे। देवा ऊचुः अपराधं क्षमस्व अम्ब पाहि दीनान् त्वद् उद्भवान्। कोपं संहर देवेशि स भयाः रूपदर्शनात्। का ते स्तुतिः प्रकर्तव्या पामरैः निर्जरैः इह। स्वस्य अपि अज्ञेय एव असौ यावान् यश्च स्वविक्रमः। तद्वर्गजायमानानां कथं स विषयः भवेत्। नमस्ते भुवनेशानि नमस्ते प्रणवात्मिके। सर्ववेदान्तसंसिद्धे नमो ह्रीङ्कारमूर्तये। यस्मादग्निः समुत्पन्नः यस्मात् सूर्यश्च चन्द्रमाः यस्मादोषधयः सर्वाः तस्मै सर्वात्मने नमः। यस्माच्च देवाः सम्भूताः साध्याः पच्चिन एव च पशवश्च मनुष्याश्च तस्मै सर्वात्मने नमः। प्राणापान
दानो व्रीहि यवौ तपश्रद्धा श्रुतं तथा ब्रह्मचर्यं विधिश्चैव यस्मात् तस्मै नमो नमः सप्तप्राणार्चिषः यस्मात् समिदः सप्त एव च होमाः सप्त तथा लोकाः तस्मै सर्वात्मने नमः यस्मात् समुद्रा गिरयः सिन्धवः प्रचरन्ति च यस्मादौषधयः सर्वाः रसाः तस्मै नमो नमः यस्माद् यज्ञः समुद्भूतः दीक्षायूपश्च दक्षिणाः ऋचः यजूंषि सामानि तस्मै सर्वात्मने नमः नमः पुरस्तात् पृष्ठे च नमस्ते पार्श्वयोः द्वयोः अधौ ऊर्ध्वं चतुर्दिक्षु मातः भूयो नमो नमः उपसंहर देवेशी रूपमेतदलौकिकं तदेव दर्शय अस्माकं रूपं सुन्दरसुन्दरम् श्री व्यास उवाच इति भीतान् सुरान् दृष्ट्वा जगदम्बा कृपा अर्णवा संहृत्य रूपं घोरं तद् दर्शयामास सुन्दरं पाश अंकुशवरा अभीतिधरं सर्वांगकोमलं करुणापूर्णनयनं मन्दस्मितमुकाम्बुजं दृष्ट्वा तत्सुन्दरं रूपं तथा भीतिविवर्जिताः शान्तचित्ताः प्रणयमुहूर्ते हर्षगद्गदनिस्वनाः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां सप्तमस्कन्धे श्रीदेवी विराडरूपदर्शनसहितं देवकृत तत्स्तववर्णनं नाम त्रयस्त्रिंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ चतुस्त्रिंशोऽध्यायः। देवी उवाच क्व यूयं मन्दभाग्याः वै क्व इदं रूपं महाद्भुतं तथा विभक्तवात्सल्यात् ईदृशं दर्शितं मया न वेद अध्ययनैः योगैः न दानैः तपसा इज्यया रूपं द्रष्टुम् इदं शक्यं केवलं मत्कृपां विना प्रकृतं शृणु राजेन्द्र परमात्मा अत्र जीवताम् उपाधियोगात् सम्प्राप्तः कर्तृत्वादिकम् अपि उत क्रियाः करोति विविधाः धर्म अधर्म एकहेतवः नानायोनिः ततः प्राप्य सुखदुःखैश्च युज्यते पुनः संस्कृतिवशात् नानाकर्मरतः सदा नानादेहान् समाप्नोति सुखदुःखैश्च युज्यते घटीयन्त्रवत् एतस्य न विरामः कदापि हि अज्ञानमेव मूलं स्यात् ततः कामक्रियाः ततः तस्माद् अज्ञाननाशाय यतेत नियतं नरः एतद् हि जन्मसाफल्यं यद् अज्ञानस्य नाशनं पुरुषार्थसमाप्तिश्च जीवन्मुक्तदशापि च अज्ञाननाशने शक्ता विद्या एव तु पठीयसी न कर्म तज्जं न उपास्तिः विरोध अभावतः गिरे प्रत्युत आशा अज्ञाननाशे कर्मणा नैव भव्यताम् अनर्थदानि कर्माणि पुनः पुनः उशन्ति ततो रागः ततो द्वेषः ततो अनर्थः महान् भवेत् तस्मात् सर्वप्रयत्नेन ज्ञानं सम्पादयेत् नरः कुर्वन् एव इह कर्माणि इति अतः कर्म अपि आवश्यकम् ज्ञानादेव हि कैवल्यम् अतः स्यात् तत् समुच्चयः सहायतां व्रजेत् कर्म ज्ञानस्य हितकारी च इति केचिद् वदन्ति अत्र तद्विरोधात् न सम्भवेत् ज्ञानात् हृद्ग्रन्थिभेदः स्यात् हृद्ग्रन्थौ कर्मसम्भवः यौगपद्यं न सम्भाव्यं विरोधात्तु ततः तयोः तमप्रकाशयोः यद्वद् यौगपद्यं न सम्भवी तस्मात् सर्वाणि कर्माणि वैदिकानि महामते चित्तशुद्धि अन्तम् एव स्युः तानि कुर्यात् प्रयत्नतः शमः दमः तितिक्षा च वैराग्यं सत्त्वसम्भवः तावत्पर्यन्तमेव स्युः कर्माणि न ततः परं तदन्ते चैव सन्न्यस्य संश्रयेत् गुरुम् आत्मवान् श्रोत्रियं ब्रह्मनिष्ठं च भक्त्या निर्व्याजया पुनः वेदान्तश्रवणं कुर्यात् नित्यमेव अतन्त्रितः तत्त्वमसि आदिवाक्यस्य नित्यम् अर्थं विचारयेत् तत्त्वमसि आदिवाक्यं तु जीवब्रह्मैक्यबोधकम् ऐक्ये ज्ञाते निर्भयः तु मद्रूपः हि प्रजायते पदार्थ अवगतिः पूर्वं वाक्यार्थ अवगतिः ततः
तत्पदस्य च वाक्यार्थः गिरे अहं परिकीर्तितः त्वं पदस्य च वाच्यार्थः जीव एव न संशयः उभयोः ऐक्यम् असिना पदेन प्रोच्यते बुधैः वाच्यार्थयोः विरुद्धत्वात् ऐक्यं नैव घटेतः लक्षणातः प्रकर्तव्या तत्त्वमोः श्रुतिसंस्थयोः छिन्मात्रं तु तयोः लक्ष्यं तयोः ऐक्यस्य सम्भवः तयोः ऐक्यं तथा ज्ञात्वा स्व अभेदेन अद्वयः भवेत् देवदत्त स एव अयम् इतिवत् लक्षणा स्मृता स्थूलादिदेहरहितः ब्रह्म सम्पद्यते नरः पञ्चीकृतमहाभूत सम्भूतः स्थूलदेहकः भोग आलयः जराव्याधि संयुतः सर्वकर्मणां मिथ्याभूतः अयम् आभाति स्फुटं मायामयत्वतः सो अयं स्थूल उपाधिः स्यात् आत्मनः मे नगेश्वर ज्ञानकर्मेन्द्रिययुतं प्राण पञ्चकसंयुतं मनोबुद्धियुतं च एतत् सूक्ष्मं तत् कवयः विदुः अपञ्चीकृतभूत उत्थं सूक्ष्मदेहः अयमात्मनः द्वितीयः अयम् उपाधिः स्यात् सुखादेहे अवबोधकः अनादि अनिर्वाच्यम् इदम् अज्ञानं तु तृतीयकः देहो अयम् आत्मनः भाति कारणात्मानगेश्वर उपाधिविलये जाते केवलात्मा अवशिष्यते देहत्रये पञ्चकोशाः अन्तस्थाः सन्ति सर्वदा पञ्चकोशपरित्यागे ब्रह्मपुच्छं हि लभ्यते नेति नेति इत्यादि वाक्यैः मम रूपं यदुच्यते न जायते म्रियते तत् कदाचित् न अन्यं भूत्वा न बभूव कश्चित् अजः नित्यः शाश्वतो अयं पुराणः न हन्यते हन्यमाने शरीरे हन्ता चेत् मन्यते हन्तुं हतश्चेत् मन्यते हतम् उभौ तौ न विजानीतः न अयं हन्ति न हन्यते अणोरणीयान् महतो महीयान् आत्मा अस्य जन्तोः निहितः गुहायां तम् अक्रतुः पश्यति वीतशोकः धातुः प्रसादात् महिमानमस्य आत्मानं रतिनं विद्धि शरीरं रथमेव तु बुद्धिं तु सारथिं विद्धि मनःप्रग्रहमेव च इन्द्रियाणि हयानाहुः विषयान् तेषु गोचरान् आत्म इन्द्रियमनोयुक्तं भोक्ता इति आहुः मनीषिणः यस्तु अविद्वान् भवति च अमनस्कश्च सदा अशुचिः न तत्पदम् अवाप्नोति संसारं च अधिगच्छति यस्तु विज्ञानवान् भवति स मनस्कः सदा शुचिः स तु तत्पदमाप्नोति यस्मात् भूयः न जायते विज्ञानसारथिः यस्तु मनःप्रग्रहवान् नरः सो अध्वनः पारमाप्नोति मदीयं यत्परं पदम् इत्थं श्रुत्या च मत्या च निश्चित्य आत्मानमात्मना भावयेत् माम् आत्मरूपां निधिध्यासनतः अपि च योगवृत्तेः पुरासस्मिन् भावयेत् अक्षरत्रयं देवी प्रणवसंज्ञस्य ध्यानार्थं मन्त्रवाचयोः हकारस्थूलदेहः स्यात् रकारः सूक्ष्मदेहकः ईकारः कारण आत्मा असौ ह्रीकारः अहं तुरीयकम् एवं समष्टिदेहे अपि ज्ञात्वा बीजत्रयं क्रमात् समष्टिव्यष्टियोः एकत्वं भावयेत् मतिमान् नरः समाधिकालात् पूर्वं तु भावयित्वा एवम् आदृतः तदोऽध्यायेत् लीन अक्षः देवी मां जगदीश्वरीं प्राणापानौ समाकृत्वा नासाभ्यन्तरचारिणौ निवृत्तविषय आकांक्षः वीतदोषः विमत्सरः भक्त्या निर्व्याजया युक्तः गुहायां निस्वने स्थले हकारं विश्वम् आत्मानं रकारे विलापयेत् रकारं तैजसं देवम् ईकारे प्रविलापयेत् ईकारं या प्राज्ञम् आत्मानं ह्रीकारे प्रविलापयेत्
वाच्यवाचकताहीनं द्वैतभावविवर्जितम् अखण्डं सच्चिदानन्दं भावयेत् तत्शिखान्तरे इति ध्यानेन मां राजन् साक्षात्कृत्य नरोत्तमः मद्रूप एव भवति द्वयोः अपि एकता यतः योगयुक्तया अनया दृष्ट्वा माम् आत्मानं परात्परम् अज्ञानस्य सकार्यस्य तत्क्षणे नाशकः भवेत् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां सप्तमस्कन्धे देवी गीतायां ज्ञानस्य मोक्षहेतुत्ववर्णनं नाम चतुस्त्रिंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ पञ्चत्रिंशोऽध्यायः। हिमालय उवाच योगं वद महेशानि स अङ्गं संवित्प्रदायकं कृतेन येन योग्यो अहं भवेयं तत्त्वदर्शने। देवी उवाच न योगः न वसः पृष्ठे न भूमौ न रसातले ऐक्यं जीवात्मनोः आहुः योगं योगविशारदाः तत्प्रत्यूहाः षडाख्याताः योगविघ्नकर अनग कामक्रोधौ लोभमोहौ मदमात्सर्यसज्ञकौ योग अङ्गैः एव भित्त्वा तानि योगिनः योगमाप्नुयुः यमं नियमम् आसन प्राणायामौ ततः परं प्रत्याहारं धारणाज्ञं ध्यानं सार्धं समाधिना अष्ट अङ्गानि आहुः एतानि योगिनां योगसाधने अहिंसा सत्यम् अस्तेयं ब्रह्मचर्यं दया आर्जवं क्षमा धृतिः मित आहारः शौचं च इति मया दश तपःसन्तोष आस्तिक्यं दानं देवस्य पूजनं सिद्धान्तश्रवणं चैव ह्रीः मतिश्च जपो हुतं दश एते नियमाः प्रोक्ताः मया पर्वतनायक पद्मासनं स्वस्तिकं च भद्रं वज्रासनं तथा वीरासनम् इति प्रोक्तं क्रमात् आसनपञ्चकम् ऊर्वोः उपरि विन्यस्य सम्यक् पादतले शुभे अङ्गुष्ठौ च निबध्नीयात् हस्ताभ्यां व्युत्क्रमात् ततः पद्मासनम् इति प्रोक्तं योगिनां हृदयङ्गमम् जानु ऊर्वोः अन्तरे सम्यक् कृत्वा पादतले शुभे ऋजुकायः विषेद्योगी स्वस्तिकं तत् प्रचक्षते सीवन्त्याः पार्श्वयोः अन्यस्य गुल्फयुग्मं सुनिश्चितं वृषण अधः पार्ष्णिभ्यां परिबन्धयेत् भद्रासनम् इति प्रोक्तं योगिभिः परिपूजितम् ऊर्वोः पादौ क्रमात्म्यस्य जान्वोः प्रत्यङ्मुख अङ्गुली करौ विदद्यात् आख्यातं वज्रासनम् अनुत्तमम् एकं पादम् अधकृत्वा विन्यस्य ऊरुं तथा उत्तरे ऋजुकायः विषेद्योगी वीरासनम् इति ईरितम् इडयाकर्षयेद्वायुं ब्राह्मं बाह्यं षोडश मात्रया धारयेत् पूरितं योगी चतुष्षष्ट्या तु मात्रया सुषुम्ना मध्यगं सम्यक् 32 मात्रया शनैः नाढ्या पिङ्गलया चैव रेचयेत् योगवित्तमः प्राणायामम् इमं प्राहुः योगशास्त्रविशारदाः भूयः क्रमात् तस्य बाह्यम् एवं समाचरेत् मात्रावृद्धिक्रमेण एव सम्यक् 12-16 जपध्यानादिभिः सार्धं स गर्भं तं विदुः बुधाः तद् अपेतं विगर्भं च प्राणायामं परे विदुः क्रमात् अभ्यस्यतः पुंसः देहे स्वेद उद्गमः अधमः मध्यमः कम्पसंयुक्तः भूमित्यागः परोमतः उत्तमस्य गुण अवाप्तिः यावत् शीलनम् इष्यते इन्द्रियाणां विचरतां विषयेषु निर्गलं बलात् आहरणं तेभ्यः प्रत्याहारः अभिधीयते अङ्गुष्ठगुल्फजानूरु मूलादः लिङ्गनाभिषु हृद् ग्रीवा कण्ठदेशेषु लम्बिकायां ततोनसि भ्रूमध्ये मस्तके मूर्ध्नि 12 यथाविधि धारणं प्राणमारुतः धारणा इति निगद्यते समाहितेन मनसा चैतन्य अन्तरवर्तिनाम् आत्मनि अभीष्टदेवानां ध्यानमिह उच्यते समत्वभावना नित्यं जीवात्म परमात्मनोः समाधिम् आहुः मुनयः प्रोक्तम्
अष्टाङ्गलक्षणं प्रोक्तम् अष्टाङ्गलक्षणम् इदानीं कथयेते अहं मन्त्रयोगम् अनुत्तमं विश्वं शरीरम् इति उक्तं पञ्चभूतात्मकं नग चन्द्र सूर्य अग्नितेजोभिः जीवब्रह्म ऐक्यरूपकं तिस्रः कोट्यः तद् अर्धेन शरीरे नाड्यः मताः तासु मुख्या दशप्रोक्ताः ताभ्यः तिस्रः व्यवस्थिताः प्रधानाः मेरुदण्डे अत्र चन्द्रसूर्य अग्निरूपिणी इडा वामे स्थिता नाडी शुभ्रा तु चन्द्ररूपिणी शक्तिरूपा तु सा नाडी साक्षात् अमृतविग्रह दक्षिणे या पिङ्गळ आख्या पुंरूपा सूर्यविग्रह सर्वतेजोमयी सा तु सुषुम्ना वह्निरूपिणी तस्य मध्ये विचित्र आख्ये इच्छाज्ञानक्रियात्मकं मध्ये स्वयंभूलिङ्गं तु कोटिसूर्यसमप्रभं तद् ऊर्ध्वं माया बीजं तु हर आत्मा बिन्दुनादकम् तदूर्ध्वं तु शिखाकार कुण्डली रक्तविग्रह देव्यात्मिका तु सा प्रोक्ता मद अभिन्ना नगाधिप तद्बाह्ये हेमरूपाभं व आदि स अन्त चतुर्दलं धृतहेमसमप्रख्यं पद्मं तत्र विचिन्तयेत् तदूर्ध्वं तु अनलप्रख्यं षड्दलं हीरकप्रभं ब आदि ल अन्तषड्वर्णेन स्व अधिष्ठानम् अनुत्तमं मूलम् आधारषट्कोणं मूलाधारं ततो विदुः स्वशब्देन परं लिङ्गं स्वाधिष्ठानं ततो विदुः तदूर्ध्वं नाभिदेशे तु मणिपूरं महाप्रभं मेघ आभं विद्युत् आभं च बहुतेजोमयं ततः मणिवत् भिन्नं तत्पद्मं मणिपद्मं तथा उच्यते दशभिश्च दलैः युक्तं ड आदि फ अन्त अक्षरान्वितं विष्णुना अधिष्ठितं पद्मं विष्णु आलोकनकारणं तद् ऊर्ध्वेन आहतं पद्मम् उद्यत् आदित्यसन्निभं ख आदि ठ अन्तदलैः अर्कपत्रैश्च सम् अधिष्ठितं तन्मध्ये बाणलिङ्गं तु सूर्य अयुतसमप्रभं शब्दब्रह्ममयं शब्द अनाहतं तत्र दृश्यते अनाहत आख्यं तत्पद्मं मुनिभिः परिकीर्तितम् आनन्दसदनं तत्तु पुरुष अधिष्ठितं परं तद् ऊर्ध्वं तु विशुद्ध आख्यं दलं षोडशपङ्कजं स्वरैः षोडशभिः युक्तं धूम्रवर्णं महाप्रभं विशुद्धं तनुते यस्मात् जीवस्य हंसलोकनात् विशुद्धं पद्म आख्यातम् आकाश आख्यं महा अद्भुतम् आज्ञाचक्रं तद् ऊर्ध्वं तु आत्मना अधिष्ठितं परम् आज्ञाचक्रमणं तत्र तेन आज्ञा इति प्रकीर्तितं द्विदलं च संयुक्तं पद्मं तत्सु मनोहरं कैलास आख्यं च तद् ऊर्ध्वं तु रोदिनी तु तद् ऊर्ध्वतः एवं तु आधारचक्राणि प्रोक्तानि तव सुव्रत सहस्रारयुतं बिन्दुस्थानं तद् ऊर्ध्वम् ईरितम् इति एतत् कथितं सर्वं योगमार्गम् अनुत्तमम् आदौ पूरकयोगेन अपि आधारे योजयेत् मनः गुदमेढ्र अन्तरे शक्तिः ताम् आकुञ्च्य प्रबोधयेत् लिङ्गभेदक्रमेण एव बिन्दुचक्रं च प्रापयेत् शम्भुना तां परां शक्तिं एकीभूतां विचिन्तयेत् तत्र उत्थित अमृतं यत्तु धृतलाक्षारसोपमं पाययित्वा तु तां शक्तिं मायाख्यां योगसिद्धिदां षट्चक्रदेवताः तत्र सन्तर्प्य अमृतधारया आनयेत्तेन मार्गेण मूलाधारं ततः सुधीः एवम् अभ्यस्यमानस्य
अपि अगनि निश्चितं पूर्वोक्तदूषिता मन्त्राः सर्वे सिद्ध्यन्ति न अन्यथा जरामरणदुःखाद्यैः मुच्यते भवबन्धनात् ये गुणाः सन्ति देव्याः मे जगन्मातुः यथा तथा ते गुणाः साधकवरे भवन्ति एव न च अन्यथा इति एवं कथितं तात वायुधारणम् उत्तमम् इदानीं धारणा आख्यं तु शृणुष्व अवहितः मम दिक्कालादि अनविच्छिन्न देव्यां चेतः विदाय च तन्मयः भवति क्षिप्रं जीवब्रह्मैक्ययोजनात् अथवा समलं चेतः यदि क्षिप्रं न सिद्ध्यति तदा अवयवयोगेन योगी योगात् सम् अभ्यसेत् मदीयहस्तपाद आदौ अङ्गे तु मधुरे नघ चित्तं संस्थापयेत् मन्त्री स्थानं स्थानजयात् पुनः विशुद्धचित्तः सर्वस्मिन् रूपे संस्थापयेत् मनः यावत् मनोलयं याति देव्यां संविधिपर्वत तावत् इष्टमनुं मन्त्री जपहोमैः सम् अभ्यसेत् मंत्र अभ्यासेन योगेन ज्ञेयज्ञानाय कल्पते न योगेन विना मन्त्रः न मन्त्रेण विना हि सः द्वयोः अभ्यासयोगो हि ब्रह्मसंसिद्धिकारणं तमः परिवृते गेहे घटः दीपेन दृश्यते एवं मायावृतः हि आत्मा मनुना गोचरीकृतः इति योगविधिः कृष्णः स अङ्गः प्रोक्तः मया अधुना गुरु उपदेशतः ज्ञेयः न अन्यथा शास्त्रकोटिभिः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां सप्तमस्कन्धे देवी गीतायां मन्त्रसिद्धिसाधनवर्णनं नाम 35 सर्वं जगदम्बार्पणमस्तु। अथ 36 देवी उवाच इत्यादियोगयुक्तात्मा ध्यायेत् मां ब्रह्मरूपिणी भक्त्या निर्व्याजया राजन् आसने समुपस्थितः आविः सन्निहितं गुहाचरं नाम महत्पदम् अत्र तत्सर्वम् अर्पितं येजत् प्राणनिमिषच्च यत् एतज्जानद सदसद्वरेण्यं परं विज्ञानात् यद्वरिष्ठं प्रजानां यद् अर्चिमत् यद् अणुभ्यः अणु च यस्मिन् लोकाः निहिताः लोकिनश्च तद् अक्षरं ब्रह्म स प्राणः तद् वाङ्मनः तद् एतत् सत्यम् अमृतं तद् एतद् हव्यं सौम्य विद्धि धनुर्गृहीत्वा उपनिषदं महास्त्रं शरं हि उपासानिशितं सन्दीयत आयं यतद् भावगतेन चेतसा लक्ष्यं तदेव अक्षरं सौम्य विद्धि प्रणवः धनुः शरः हि आत्मा ब्रह्म तत् लक्ष्यम् उच्यते अप्रमत्तेन भेदव्यं शरवत् तन्मयः भवेत् यस्मिन् द्यौश्च पृथिवी चान्तरिक्षम् ओथं मनस्सः प्राणैश्च सर्वैः तमेव एकं जानत आत्मानम् अन्या वाचः विमुञ्चत अमृतस्य एष सेतुः अरा इव रतनाभौ संहता यत्र नाड्यः स एषः अन्तश्चरते बहुधा जायमानः ओमित्येवं ध्यायत आत्मानं स्वस्तिवः पाराय तमसः परस्तात् दिव्ये ब्रह्मपुरे व्योम्नि आत्मा सत्प्रतिष्ठितः मनोमयः प्राणशरीरनेथा प्रतिष्ठितः अन्ये हृदयं सन्निधाय तद्विज्ञानेन परिपश्यन्ति धीराः आनन्दरूपम् अमृतं यद्विभाति विद्यते हृदयग्रन्थिः छिद्यन्ते सर्वसंशयाः क्षीयन्ते च अस्य कर्माणि तस्मिन् दृष्टे परावरे हिरण्मये परे कोशे विराजं ब्रह्मनिष्कलं तत्शुभ्रं ज्योतिषां ज्योतिः तद् यद् आत्मविदः विदुः न तत्र सूर्यो भाति न चन्द्रतारकं न इमा विद्युतः भान्ति कुतो अयम् अग्निः तमेव भान्तं अनुभाति सर्वं तस्य भासा सर्वमिदं विभाति ब्रह्मा एव इदम् अमृतं पुरस्ताद्
ब्रह्म पश्चात् ब्रह्म दक्षिणतः च उत्तरेण अधश्च ऊर्ध्वं च प्रसृतं ब्रह्मैव इदं विश्वं वरिष्ठम् एतादृक् अनुभवः यस्य स कृतार्थः नरोत्तमः ब्रह्मभूतः प्रसन्नात्मा न शोचन्ति न काङ्क्षति द्वितीयाद्वै भयं राजन् तद् अभावात् बिभेति न तद्वियोगः मे अपि अस्ति मद्वियोगः अपि तस्य न अहमेव सः एव अहं वै निश्चितं विद्धि पर्वत मद्दर्शनं तु तत्र स्यात् यत्र ज्ञानी स्थितः मम न अहं तीर्थेन कैलासे वैकुण्ठे वा न कर्हिचित् वसामि किन्तु मज्ञानिहृदय अम्बोजमध्यवे मत्पूजाकोटिफलदं सकृत् मज्ञानिनः अर्चनं कुलं पवित्रं तस्य अस्ति जननी कृतकृत्यका विश्वम्बरा पुण्यवती चिल्लयः यस्य चेतसः ब्रह्मज्ञानं तु यत्पृष्ठं त्वया पर्वतसत्तम कथितं तन्मया सर्वं न अतः वक्तव्यमस्ति हि इदं ज्येष्ठाय पुत्राय भक्तियुक्ताय शीलिने शिष्याय च यथा उक्ताय वक्तव्यं न अन्यथा क्वचित् यस्य देवे पराभक्तिः यथा देवे तथा गुरौ तस्य एते कथिता हि अर्थाः प्रकाशन्ते महात्मनः येन उपदिष्टा विद्या इयं स एव परमेश्वरः यस्य अयं सुकृतं कर्तुम् असमर्थः ततो ऋणी पित्रोः अपि अधिकः प्रोक्तः ब्रह्म जन्म प्रदायकः पितृजातं जन्म नष्टं न इत्थं जातं कथाचन तस्मै न द्रुह्येत इत्यादि निगमः अपि अवदत् नग तस्मात् शास्त्रस्य सिद्धान्तः ब्रह्मदाता गुरुः परः शिवे रुष्टे गुरुः त्राता गुरौ रुष्टे न शङ्करः तस्मात् सर्वप्रयत्नेन श्रीगुरुं तोषयेत् नग कायेन मनसा वाचा सर्वदा तत्परः भवेत् अन्यथा तु कृतघ्नः स्यात् कृतघ्ने नास्ति निष्कृतिः इन्द्रेण अथर्वणाय उक्ता शिरच्छेदप्रतिज्ञया अश्विभ्यां कथने तस्य शिरच्छिन्नं च वज्रिणा अश्वीयं तच्छिरः नष्टं दृष्ट्वा वैद्यौ सुरोत्तमौ पुनः संयोजितं स्वीयं ताभ्यां मुनिशिरः तदा इति सङ्कटसम्पाद्या ब्रह्मविद्या नगाधिप लब्धा येन स धन्यः स्यात् कृतकृत्यश्च बोधर इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां सप्तमस्कन्धे देवी गीतायां ब्रह्मविद्या उपदेशवर्णनं नाम 36 सर्वं जगदम्बार्पणमस्तु। अथ 37 हिमालय उवाच स्वीयां भक्तिं वदस्व अम्ब येन ज्ञानं सुखेन हि जायेत मनुजस्य अस्य मध्यमस्य अविरागिणः देवी उवाच मार्गाः त्रयः मे विख्याताः मोक्षप्राप्तौ नगाधिप कर्मयोगः ज्ञानयोगः भक्तियोगश्च सप्तम त्रयाणामपि अयं योग्यः कर्तुं शक्यः अस्ति सर्वथा सुलभत्वात् मानसत्वात् कायचित्तादि अपीडनात् गुणभेदान् महामनुष्याणां सा भक्तिः त्रिविधा मता परपीडां समुद्दिश्य दम्भं कृत्वा पुरस्सरं मात्सर्यक्रोधयुक्तः यः तस्य भक्तिः तु तामसी परपीडादिरहितः स्वकल्याणार्थमेव च नित्यं सकामः हृदयं यशो अर्ति भोगलोलुपः तत्तत्फलसमवाप्त्यै माम् उपास्ते अतिभक्तितः भेदबुद्ध्या तु मां स्वस्मात् अन्यां जानाति पामरः तस्य भक्तिः समाख्याता नगाधिप तु राजसी परमेश अर्पणं कर्म पाप संक्षालनाय च वेदोक्तत्वात् अवश्यं तत् कर्तव्यं तु मया अनिशम् इति निश्चितबुद्धिस्तु भेदबुद्धिम् उपाश्रितः करोति प्रीतये कर्म भक्तिः सा नग सात्विकी परभक्तेः प्रापिका इयं भेदबुद्धि अवलम्बनात् पूर्वप्रोक्ते हि उभे भक्ति न
परप्रापिके मते अधुना परभक्तिं तु प्रोच्यमानां निबोध मे मद्गुणश्रवणं नित्यं मम नाम अनुकीर्तनं कल्याणगुणरत्नानाम् आकरायां मयि स्थिरं चेतसः वर्तनं चैव तैलधारा समं तदा हेतुः तु तत्र को वापि न कदाचित् भवेदपि सामीप्य सार्ष्टि सायुज्य सालोक्यानां न च एषणा मत्सेवातः अधिकं किञ्चित् नैव जानाति कर्हिचित् सेव्य सेवकताभावात् तत्र मोक्षं न वाञ्छति पर अनुरक्त्या मामेव चिन्तयेत् यः हि अतन्द्रितः स्व अभिधेन एव मां नित्यम् अभेदेन एव मां नित्यं जानाति न विभेदतः मद्रूपत्वेन जीवानां चिन्तनं कुरुते तु यः यथा स्वस्य आत्मनि प्रीतिः तथा एव च परात्मनि चैतन्यस्य समानत्वात् न भेदं कुरुते तु यः सर्वत्र वर्तमानां मां सर्वरूपां च सर्वदा नमते यजते चैवापि चाण्डालान्तम् ईश्वर न कुत्रापि द्रोहबुद्धिं कुरुते भेदवर्जनात् मत्स्थानदर्शने श्रद्धा मद्भक्तदर्शने तथा मत्शास्त्रश्रवणे श्रद्धा मन्त्रतन्त्रादिषु प्रभो मयि प्रेम आकुलमति रोमाञ्चिततनुः सदा प्रेम अश्रुजलपूर्ण अक्षः कण्ठगद्गदनिस्वनः अनन्येन एव भावेन पूजयेत्यः नराधिप माम् ईश्वरीं जगद्योनिं सर्वकारणकारणां व्रतानि मम दिव्यानि नित्यनैमित्तिकानि अपि नित्यं यः कुरुते भक्त्या वित्तशाठ्य विवर्जितः मद उत्सवदिदृक्षा च मद उत्सवकृतिः तथा जायते यस्य नियतं स्वभावातेव भूधर उच्चैः गायंश्च नामानि मम एव खलु नृत्यति अहङ्कारादिरहितः देहतादात्म्यवर्जितः प्रारब्धेन यथा यच्च क्रियते तत्तथा भवेत् न मे चिन्ता अस्ति तत्रापि देहसंरक्षणादिषु इति भक्तिस्तु या प्रोक्ता परभक्तिस्तु संस्मृता यस्यां देवी अतिरिक्तं तु न किञ्चिदपि भाव्यते इत्थं जाता पराभक्तिः यस्य बोधरतत्त्वतः तदा एव तस्य चिन्मात्रे मद्रूपे विलयः भवेत् भक्तेः हेतु या पराकाष्ठा सा एव ज्ञानं प्रकीर्तितं वैराग्यस्य च सीमा सा ज्ञाने तद् उभयं यतः भक्तौ कृतायां यस्य अपि प्रारब्धवशतः न जायते मम ज्ञानं मणिद्वीपं स गच्छति तत्र गत्वा अखिलान् भोगान् अनिच्छन्नपि च ऋच्छति तदन्ते मम चिद्रूप ज्ञानं सम्यक् भवेत् नग तेन मुक्तः सदा एव स्यात् ज्ञानात् मुक्तिः न च अन्यथा इह एव यस्य ज्ञानं स्यात् हृद्गत प्रत्यगात्मनः मम संवित् परतनोः तस्य प्राणा व्रजन्ति न ब्रह्म एव संस्थद आप्नोति ब्रह्मवेद यः कण्ठचामीकर समम् अज्ञानात् तिरोहितं ज्ञानात् अज्ञाननाशेन लब्धमेवं हि लभ्यते विदित अविदितात् अन्यत् न गौतम वपुः मम यदा आदर्शे तथा आत्मनि यथा जले तथा पितृलोके छाया आतपौ यथा स्वच्छौ विविक्तौ तद्वदेव हि मम लोके भवेत् ज्ञानं द्वैतभावविवर्जितं यस्तु वैराग्यवान् एव ज्ञानहीनः म्रियेत चेत् ब्रह्मलोके वसेत् नित्यं यावत् कल्पं ततः परं शुचीनां श्रीमतां गेहे भवेत् तस्य जनिः पुनः
करोति साधनं पश्चात् ततः ज्ञानं हि जायते अनेकजन्मभिराजन् ज्ञानं स्यात् नैकजन्मना ततः सर्वप्रयत्नेन ज्ञानार्थं यत्नम् आश्रयेत् नो चेत् महान् विनाशः स्यात् जन्म एतत् दुर्लभं पुनः तत्रापि प्रथमे वर्णे वेदप्राप्तिश्च दुर्लभा शमादिषट्कसम्पत्तिः योगसिद्धिः तथैव च तथा उक्तं गुरुप्राप्तिः तथा उत्तमगुरुप्राप्तिः सर्वमेव अत्र दुर्लभं तथा इन्द्रियाणां पटुता संस्कृतत्वं तनोः तथा अनेकजन्मपुण्यैः तु मोक्ष इच्छा जायते ततः साधने सफले अपि एवं जायमाने अपि यो नरः ज्ञानार्थं नैव यतते तस्य जन्म निरर्थकं तस्मात् राजन् यथाशक्त्या ज्ञानार्थं यत्नमाश्रयेत् पदे पदे अश्वमेधस्य फलम् आप्नोति निश्चितं घृतम् इव पयसि निगूढं भूते भूते च वसति विज्ञानं सततं मन्थयितव्यं मनसा मन्थानभूतेन ज्ञानं लब्ध्वा कृतार्थः स्यात् इति वेदान्तडिण्डिमः सर्वम् उक्तं समासेन किं भूयः श्रोतुमिच्छसि इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां सप्तमस्कन्धे देवी गीतायां भक्तिमहिमवर्णनं नाम 37 सर्वं जगदम्बार्पणमस्तु। अथ 38 हिमालय उवाच कति स्थानानि देवेशि द्रष्टव्यानि महीतले मुख्यानि च पवित्राणि देवी प्रियतमानि च व्रतानि अपि यथायानि तुष्टिदानि उत्सवापि तत्सर्वं वद मे मातः कृतकृत्यः यतो नरः देवी उवाच सर्वं दृश्यं मम स्थानं सर्वे काला व्रतात्मकाः उत्सवाः सर्वकालेषु यतो अहं सर्वरूपिणी तथा विभक्तवात्सल्यात् किञ्चित् किञ्चित् अत उच्यते शृणुष्व अवहितः भूत्वा नगराज वचो मम कोलापुरं महास्थानं यत्र लक्ष्मीः सदा स्थिता मातुपुरं द्वितीयं च रेणुकाधिष्ठितं परं तुलजापुरं तृतीयं स्यात् सप्तशृङ्गं तथैव च हिङ्गुलाया महास्थानं ज्वालामुख्याः तथैव च शाकम्भर्याः परं स्थानं भ्रामर्याः स्थानम् उत्तमं श्रीरक्तदन्तिकास्थानं दुर्गास्थानं तथैव च विन्ध्याचलनिवासिन्याः स्थानं सर्वोत्तमोत्तमम् अन्नपूर्णा महास्थानं काञ्चीपुरमनुत्तमं भीमादेव्या परं स्थानं विमलास्थानमेव च चन्द्रला महास्थानं कौशिकी स्थानमेव च नीलाम्बायाः परं स्थानं नीलपर्वतमस्तके जाम्बूनदेश्वरी स्थानं तथा श्रीनगरं शुभं गुह्यकाल्या महास्थानं नेपाले यत्प्रतिष्ठितं मीनाक्ष्याः परमं स्थानं यच्च प्रोक्तं चिदम्बरे वेदारण्यं महास्थानं सुन्दर्याः समधिष्ठितं एकाम्बरं महास्थानं पराशक्त्या प्रतिष्ठितं महालसा परं स्थानं योगेश्वर्याः तथैव च तथा नीलसरस्वत्याः स्थानं चीनेषु विश्रुतं वैद्यनाथे तु बगलास्थानं सर्वोत्तमं मतं श्रीभुवनेश्वर्याः मणिद्वीपं मम स्मृतं श्रीमत्त्रिपुरभैरव्याः कामाख्या योनिमण्डलं भूमण्डले श्रेत्ररत्नं महामाया अधिवासितं न अतः परतरं स्थानं क्वचिदस्ति धरातले प्रतिमासं भवेद्देवी यत्र साक्षात् रजस्वला तत्रत्या देवताः सर्वाः पर्वतात्मकतां गताः पर्वतेषु वसन्ति एव महत्यः देवताः अपि तत्रत्याः पृथिवी सर्वाः देवी रूपा स्मृता बुधैः न अतः परतरं स्थानं कामाख्या योनिमण्डलात् गायत्र्याश्च परं स्थानं श्रीमत्पुष्करमीरितम् अमरेशे चण्डिका स्यात् प्रभासे पुष्करेक्षणी नैमिषे तु महास्थाने देवी सा लिङ्गधारिणी पुरुहूता पुष्कराक्षे आषाढौ च रतिस्तथा चण्डमुण्डी महास्थाने दण्डिनी परमेश्वरी भारभूतौ भवेद्भूतिः नाकुले नकुलेश्वरी चन्द्रिका तु हरिश्चन्द्रे श्रीगौरगिरौ शाङ्गरी स्मृता जप्येश्वरी त्रिशूला स्यात् सूक्ष्मा च आम्रातक ईश्वरे
शाङ्करी तु महाकाले शर्वाणि मध्यमाभिधे केदाराख्ये महाक्षेत्रे देवी सा मार्गदायिनी भैरवाख्ये भैरवी सा गयायां मङ्गला स्मृता स्थाणुप्रिया कुरुक्षेत्रे स्वायम्भुवि अपि नाकुले कनकले भवेत् उग्रा विश्वेशा विमलेश्वरे अट्टहासे महानन्दा महेन्द्रे तु महान्तका भीमे भीमेश्वरी प्रोक्ता स्थाने वस्त्रापते पुनः भवानी शाङ्करी प्रोक्ता रुद्राणी तु अर्धकोटिके अविमुक्ते विशालाक्षी महाभागा महालये गोकर्णे भद्रकर्णी स्यात् भद्रा स्यात् भद्रकर्णके उत्पलाक्षी सुवर्णाक्षे स्थान्वीषा स्थाणुसंज्ञके कमलालये तु कमला प्रचण्डा छगमण्डके कुरण्डले त्रिसन्ध्या स्यात् माकोटे मुकुटेश्वरी मण्डलेशे शाण्डिकी स्यात् काली काळञ्जरे पुनः शङ्कुकर्णे ध्वनिः प्रोक्ता स्थूला स्यात् स्थूलकेश्वरे ज्ञानिनां हृदय अम्बोजे हृल्लेखा परमेश्वरी प्रोक्तानि इमानि स्थानानि देव्याः प्रियतमानि च तत्तक्षेत्रस्य माहात्म्यं श्रुत्वा पूर्वं न गौतम तदुक्तेन विधानेन पश्चात् देवीं प्रपूजयेत् अथवा सर्वक्षेत्राणि काश्यां सन्ति न गौतम अतः तत्र वसेत् नित्यं देवी भक्तिपरायणः तानि स्थानानि सम्पश्यन् जपन् देवीं निरन्तरं ध्यायन् तच्चरणाम्बोजं मुक्तः भवति बन्धनात् इमानि देवी नामानि प्रातरुत्थाय पठेत् भस्मी भवन्ति पापानि तत्क्षणात् नग सत्वरं श्राद्धकाले पठेत् एतानि अमलानि द्विज अग्रतः मुक्ताः तत्पितरः सर्वे प्रयान्ति परमां गतिम् अधुना कथयिष्यामि व्रतानि तव सुव्रत नारीभिश्च नरैश्चैव कर्तव्यानि प्रयत्नतः व्रतम् अनन्ततृतीयाख्यं रसकल्याणिनी व्रतम् आर्द्र आनन्दकरं नाम्ना तृतीयाया व्रतं च यत् शुक्रवारव्रतं चैव तथा कृष्णचतुर्दशी भौमवासरव्रतं चैव प्रदोषव्रतमेव च यत्र देवः महादेवः देवीं संस्थाप्य विष्टरे नृत्यं करोति पुरतः सार्धं देवैः निशामुखे तत्र उपोष्य रजन्यादौ प्रदोषे पूजयेत् शिवां प्रतिपक्षं विशेषेण तद्देवी प्रीतिकारकं सोमवारव्रतं चैव मम अतिप्रियकृत् नग तत्रापि देवीं सम्पूज्य रात्रौ भोजनमाचरेत् नवरात्रद्वयं चैव व्रतं प्रीतिकरं मम एवम् अन्यान् अपि विभो नित्यनैमित्तिकानि च व्रतानि कुरुते यो वै मत्प्रीत्यर्थं विमत्सरः प्राप्नोति मम सायुज्यं समे भक्तः समे प्रियः उत्सवान् अपि कुर्वीत दोलोत्सव मुखान् विभो शयनोत्सवं तथा कुर्यात् ततो जागरणोत्सवं रथोत्सवं च मे कुर्यात् धमनोत्सवम् एव च पवित्रोत्सवम् एव अपि श्रावणे प्रीतिकारकं मम भक्तः सदा कुर्यात् एवम् अन्यान् महोत्सवान् मद्भक्तान् भोजयेत् प्रीत्या तथा चैव सुवासिनीः कुमारी वटुकान् चापि मद्बुद्ध्या तद्गत अन्तरः वित्तशाठ्येन रहितः यजेत् एतान् सुम आदिभिः य एवं कुरुते भक्त्या प्रतिवर्षम् अतन्द्रितः स धन्यः कृतकृत्यः असौ मत्प्रीतेः पात्रमञ्जसा सर्वमुक्तं समासेन मम प्रीतिप्रदायकं न अशिष्याय प्रदातव्यं न अभक्ताय कदाचन। इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां सप्तमस्कन्धे देवी गीतायां श्रीदेव्या महोत्सवव्रतस्थानवर्णनं नाम 38 सर्वं जगदम्बार्पणमस्तु। अथ 39 हिमालय उवाच देवदेवी महेशानि करुणासागरे अम्बिके ब्रूहि पूजा विधिं सम्यक् यथावत् अधुना निजं। श्रीदेवी उवाच पक्षे पूजा विधिं राजन् अम्बिकायाः यथा प्रियम् अत्यन्तश्रद्धया सार्धं शृणु पर्वतपुङ्गव। द्विविधा मम पूजा स्यात् बाह्या च आभ्यन्तरापि च। बाह्यापि द्विविधा प्रोक्ता वैदिकी तान्त्रिकी तथा
च अपि द्विधा मूर्तिभेदेन भूधर वैदिकी वैदिकैः कार्या वेददीक्षा समन्वितैः तन्त्रोक्तदीक्षावद्भिः तु तान्त्रिकी संश्रिता भवेत्। इत्थं पूजा रहस्यं च न ज्ञात्वा विपरीतकं करोति यः नरः मूढः स पतति एव सर्वदा। तत्र या वैदिकी प्रोक्ता प्रथमा तां वदाम्यहं यन्मे साक्षात् परं रूपं दृष्टवान् असि भूधर अनन्तशीर्षनयनम् अनन्तचरणं महत् सर्वशक्तिसमायुक्तं प्रेरकं यत् परात्परं तदेव पूजयेत् नित्यं न मे ध्याये स्मरेदपि इति एतत् प्रथमा अर्चायाः स्वरूपं कथितं नग। शान्तः समाहितमनाः दम्भ अहङ्कारवर्जितः तत्परः भव तद्याजी तदेव शरणं व्रज तदेव चेतसा पश्य जप ध्यायस्व सर्वदा अनन्यया प्रेमयुक्तभक्त्या मद्भावम् आश्रितः यज्ञैः यजतपोदानैः मामेव परितोषय। इत्थं मम अनुग्रहगतः मोक्ष्यसे भवबन्धनात् मत्पराये मद आसक्तचित्ता भक्तवराः मताः प्रतिजाने भवात् अस्मात् उद्धरामि अचिरेण तु ध्यानेन कर्मयुक्तेन भक्तिज्ञानेन वा पुनः प्राप्य अहं सर्वथा राजन् न तु केवल कर्मभिः। धर्मात् संजायते भक्तिः भक्त्या संजायते परं श्रुतिस्मृतिभ्याम् उदितं यत् स धर्मः प्रकीर्तितः अन्यशास्त्रेण यः प्रोक्तः धर्म आभासस उच्यते। सर्वज्ञात् सर्वशक्तेः च मत्तः वेदसमुत्थितः अज्ञानस्य मम अभावात् अप्रमाणा न च श्रुतिः। स्मृतयश्च श्रुतेः अर्थं गृहीत्वा एव च निर्गताः मनु आदीनां श्रुतीनां च ततः प्रामाण्यमिष्यते। क्वचित् कदाचित् तन्त्रार्थ कटाक्षेण पर उदितं धर्मं वदन्ति सो अंशः तु नैव ग्राह्यः अस्ति वैदिकैः अन्येषां शास्त्रकर्तॄणाम् अज्ञानं प्रभवतु अतः अज्ञानदोष दुष्टत्वात् तद् उक्तेः न प्रमाणता। तस्मात् मुमुक्षुः धर्मार्थं सर्वथा वेदमाश्रयेत्। राज आज्ञा च यथा लोके हन्यते न कदाचन। सर्व ईशान्या मम आज्ञा सा श्रुतिः त्याज्या कथं नृभिः। मद आज्ञारक्षणार्थं तु ब्रह्मक्षत्रियजातयः मया सृष्टाः ततो ज्ञेयं रहस्यं मे श्रुतेः वचः। यदा यदा हि धर्मस्य ग्लानिर्भवति भूधर अभ्युत्थानमधर्मस्य तथा वेषान् बिभर्मि अहं। देवदैत्यविभागः च अपि अथ एव अभवत् नृप येन कुर्वन्ति तद्धर्मं तत् शिष्यार्थं मया सदा सम्पादितास्तु नरकाः त्रासः यश्रवणात् भवेत्। यो वेदधर्मम् उज्जित्य धर्मम् अन्यं समाश्रयेत् राजा प्रवासयेत् देशात् निजात् एतान् अधर्मिणः। ब्राह्मणैः न च सम्भाष्याः पंक्तिग्राह्या न च द्विजैः। अन्यानि यानि शास्त्राणि लोके अस्मिन् विविधानि च श्रुतिस्मृतिविरुद्धानि तामसानि एव सर्वशः। वामं कापालकं चैव कौलकं भैरव आगमः शिवेन मोहनार्थाय प्रणीतः न अन्यहेतुकः। दक्षशापात् भृगोः शापात् दधीचस्य च शापतः। दग्धा ये ब्राह्मणवराः वेदमार्ग बहिष्कृताः तेषाम् उद्धरणार्थाय सोपानक्रमतः सदा शैवाश्च वैष्णवाश्चैव सौराः शाक्ताः तथैव च गाणपत्या आगमाश्च प्रणीताः शाङ्करेण तु तत्र वेदविरुद्ध अंशः अपि उक्तः एव क्वचित् वैदिकैः तद्ग्रहे दोषः न भवति एव कर्हिचित् सर्वथा वेदभिन्नार्थे न अधिकारी द्विजः भवेत्।
वेद अधिकारहीनस्तु भवेत् तत्र अधिकारवान् तस्मात् सर्वप्रयत्नेन वैदिकः वेदमाश्रयेत् धर्मेण सहितं ज्ञानं परं ब्रह्म प्रकाशयेत् सर्व ऐषणाः परित्यज्य मामेव शरणं गताः सर्वभूतदयावन्तः मान अहङ्कारवर्जिताः मच्चित्ताः मद्गतप्राणाः मत्स्थानकथने रताः सन्न्यासिनः वनस्थाश्च गृहस्थाश्च ब्रह्मचारिणः उपासन्ते सदा भक्त्या योगम् ऐश्वरसंहितं तेषां नित्याभियुक्तानाम् अहम् अज्ञानजं तमः ज्ञानसूर्यप्रकाशेन नाशयामि न संशय इत्थं वैदिकपूजायाः प्रथमाया नगाधिप स्वरूपम् उक्तं संक्षेपात् द्वितीयाया अतो ब्रुवे मूर्तौ या वा स्तण्डिले वापि तथा सूर्येन्दुमण्डले जले अथवा बाणलिङ्गे यन्त्रे वापि महापटे तथा श्रीहृदय अम्बोजे ध्यात्वा देवीं परात्परां सगुणां करुणापूर्णां तरुणीम् अरुणां सौन्दर्यसारसीमां तां सर्व अवयवसुन्दरीं शृङ्गाररससम्पूर्णां सदा भक्तार्तिकातरां प्रसादसुमुखीम् अम्बां चन्द्रखण्डशिखण्डिनीं पाश अङ्कुशभर अभीति धराम् आनन्दरूपिणीं पूजयेतुपचारैश्च यथा वित्त अनुसारतः यावद् आन्तरपूजायाम् अधिकारः भवेत् न हि तावद् बाह्यम् इमां पूजां श्रयेत् जाते तु तां त्यजेत् आभ्यन्तरा तु या पूजा सा तु संवित् लयः स्मृतः संविदा एव परं रूपम् उपाधिरहितं मम अतः संविद्मद्रूपे चेतः स्थाप्यं निराश्रयं संविद्रूप अतिरिक्तं तु मिथ्या मायामयं जगत् अतः संसारनाशाय साक्षिणीम् आत्मरूपिणीं भावयेत् निर्मनस्केन योगयुक्तेन चेतसा अतः परं बाह्यपूजा विस्तारः कथ्यते मया सावधानेन मनसा शृणु पर्वतसत्तम इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां सप्तमस्कन्धे देवी गीतायां श्रीदेव्याः पूजाविधिवर्णनं नाम 49 सर्वं जगदम्बार्पणमस्तु। अथ 40 देवी उवाच प्रातरुत्थाय शिरसि संस्मरेत् पद्मम् उज्ज्वलं कर्पूरावं स्मरेत् तत्र श्रीगुरुं निजरूपिणं सुप्रसन्नं लसद्भूषा भूषितं शक्तिसंयुतं नमस्कृत्य ततो देवीं कुण्डलीं संस्मरेत् बुधः प्रकाशमानां प्रथमे प्रयाणे प्रतिप्रयाणे अपि अमृतायमानाम् अन्तः पदव्याम् अनुसञ्चरन्तीम् आनन्दरूपाम् अबलां प्रपद्ये ध्यात्वा एवं तच्छिखामध्ये सच्चिदानन्दरूपिणीं मां ध्यायेत तत शौचादिक्रियाः सर्वाः समापयेत् अग्निहोत्रं ततो हुत्वा मत्प्रीत्यर्थं द्विजोत्तमः होमान्ते स्व आसने स्थित्वा पूजासङ्कल्पमाचरेत् भूतशुद्धिं पुरा कृत्वा मातृकान्यासमेव च हृल्लेखा मातृकान्यासं नित्यमेव समाचरेत् मूलाधारे हकारं च हृदये च रकारकं भ्रूमध्ये तद् ईकारं ह्रीङ्कारं मस्तके नसेत् तत्तत् मन्त्र उदितान् अन्यान् यासान् सर्वान् समाचरेत् कल्पयेत् स्व आत्मनः देहे पीठं धर्मादिभिः पुनः ततो ध्यायेत् महादेवीं प्राणायामैः विजृम्भिते हृदम्बोजे मम स्थाने पञ्चप्रेतासने बुधः ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः एते पञ्चमहाप्रेताः पादमूले मम स्थिताः पञ्चभूतात्मका हि एते पञ्च अवस्थात्मका अपि अहं तु अव्यक्तचिद्रूपा तद् अतीता अस्मि सर्वथा ततो विष्ठरतां याताः शक्तितन्त्रेषु सर्वदा ध्यात्वा एवं मानसैः भोगैः पूजयेत् मां जपेतपि जपं समर्प्य श्रीदेव्यै ततो अर्घ्यस्थापनं चरेत् पात्र आसादनकं कृत्वा पूजाद्रव्याणि शोधयेत् जलेन तेन मनुना
च अस्त्रमन्त्रेण दैशिकैः दिग्बन्धं च पुरा कृत्वा गुरून् नत्वा ततः परं तद् अनुज्ञां समादाय बाह्यपीठे ततः परं हृदि स्थाम्भावितां मूर्तिं मम दिव्यां मनोहराम् आवाहये ततः पीठे प्राणस्थापनविद्यया आसन आवाहने च अर्घ्यं पाद्यादि आचमनं तथा स्नानं वासोद्वयं चैव भूषणानि च सर्वशः गन्धपुष्पं यथा योग्यं दत्त्वा देव्यै स्वभक्तितः यत्र स्थानम् आवृत्तीनां पूजनं सम्यगाचरेत् प्रतिवारम् अशक्तानां शुक्रवारः नियम्यते मूलदेवी प्रभारूपाः स्मर्तव्या अङ्गदेवताः तत्प्रभापटलव्याप्तं त्रैलोक्यं च विचिन्तयेत् पुनः आवृत्तिसहितां मूलदेवीं च पूजयेत् गन्धादिभिः सुगन्धैस्तु तथा पुष्पैः सुवासितैः नैवेद्यैः तर्पणैश्चैव ताम्बूलैः दक्षिणादिभिः तोषयेत् मां त्वत्कृतेन नाम्नां सहस्रकेण च कवचेन च सूक्तेन अहं रुद्रेभिः इति प्रभो देवी अथर्वशिरोमन्त्रैः हृल्लेखा उपनिषद्भवैः महाविद्यामहामन्त्रैः तोषयेत् मां मुहुर्मुहुः क्षमापयेत् जगद्धात्रीं प्रेम आर्द्रहृदयः नरः पुलकाङ्कितसर्व अङ्गैः बाष्परुद्ध अक्षिनिस्वनः नृत्यगीतादिघोषेण तोषयेत् मां मुहुर्मुहुः वेदपारायणैश्चैव पुराणैः सकलैरपि प्रतिपाद्य यतो अहं वै तस्मात् तैः तोषयेत्तु मां निजं सर्वस्वम् अपि मे स देहं नित्यशः अर्पयेत् नित्यहोमं ततः कुर्यात् ब्राह्मणाश्च सुवासिनीः वटुकान् पामरान् अन्यान् देवी बुद्ध्या तु भोजयेत् नत्वा पुनः स्वहृदये व्युत्क्रमेण विसर्जयेत् सर्वं हृल्लेखया कुर्यात् पूजनं मम सुव्रत हृल्लेखा सर्वमन्त्राणां नायिका परमास्मृता हृल्लेखाद् अर्पणे नित्यम् अहं तत्प्रतिबिम्बिता तस्मात् हृल्लेखया दत्तं सर्वमन्त्रैः समर्पितं गुरुं सम्पूज्य भूषाद्यैः कृतकृत्यत्वम् आवहेत् य एवं पूजयेत् देवीं श्रीमद्भुवनसुन्दरीं न तस्य दुर्लभं किञ्चित् कदाचित् क्वचित् अस्ति हि देहान्ते तु मणिद्वीपं मम याति एव सर्वथा ज्ञेयो देवी स्वरूपो असौ देवाः नित्यं नमन्ति तम् इति ते कथितं राजन् महादेव्याः प्रपूजनं विमृश्य एतत् अशेषेण अपि अधिकार अनुरूपतः कुरु मे पूजनं तेन कृतार्थत्वं भविष्यसि इदं तु गीताशास्त्रं मे न अशिष्याय वदेत् क्वचित् न अभक्ताय प्रदातव्यं न धूर्ताय न दुर्हृदे एतत् प्रकाशनं मातुः उद्घाटनं उरोजयोः तस्माद् अवश्यं यत्नेन गोपनीयम् इदं सदा ध्येयं भक्ताय शिष्याय ज्येष्ठपुत्राय चैव हि सुशीलाय सुवेशाय देवी भक्तियुताय च श्राद्धकाले पठेत् एतत् ब्राह्मणानां समीपतः तृप्ताः तत्पितरः सर्वे प्रयान्ति परमं पदं व्यास उवाच इत्युक्त्वा सा भगवती तत्र एव अन्तरदीयत देवाश्च मुदिताः सर्वे देवी दर्शनतः अभवन् ततो हिमालये जज्ञे देवी हैमवती तु सा या गौरी इति प्रसिद्धा आसीत् दत्ता सा शङ्कराय च ततः स्कन्दः समभूतः तारकः तेन पातितः समुद्रमन्थने पूर्वं रत्नानि आसुः नराधिप तत्र देवैः स्तुता देवी लक्ष्मी प्राप्त्यर्थम् आदरात् तेषाम् अनुग्रहार्थाय निर्गता तु रमा ततः वैकुण्ठाय सुरैः दत्ता तेन तस्य शमो अभवत् इति ते कथितं राजन् देवी माहात्म्यम् उत्तमं गौरी लक्ष्म्योः समभूतिविषयं
सम् उद्भूतिविषयं सर्वकामदं न वाच्यं तु एतद् अन्यस्मै रहस्यं कथितं यतः गीता रहस्यभूता इयं गोपनीया प्रयत्नतः सर्वमुक्तं समासेन यत्पृष्टं तत्त्वया अनग पवित्रं पावनं दिव्यं किं भूयः श्रोतुमिच्छसि इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां सप्तमस्कन्धे देवी गीतायां बाह्यपूजाविधिवर्णनं नाम 40 सप्तमस्कन्धः समाप्तः। सर्वं जगदम्बार्पणमस्तु।